सभी संस्कृत मित्रों को मेरा नमस्कार। आप सभी का हार्दिक अभिनंदन है। आज की एचपीएससी द्वारा विज्ञापित जो भर्तियां हैं उनके बारे में जो हम चर्चा कर रहे हैं, तो इस कक्षा में आप सभी का हार्दिक अभिनंदन है। तो सर्वप्रथम तो हम इसकी पूरी कक्षा की मैं आपको रूपरेखा जरूर स्पष्ट करना चाहूंगा। सर्वप्रथम तो हम इसके पाठ्यक्रम पर चर्चा करेंगे और प्रथम दृष्टया देखें तो पाठ्यक्रम संपूर्ण रूप से यूजीसी नेट का जो पाठ्यक्रम है, आप देख सकते हैं पीडीएफ में कि सीधी उसी पर मोहर लगा रखी है। तो वो ही हरियाणा पब्लिक सर्विस कमीशन ने पाठ्यक्रम के रूप में स्वीकार किया है। यही पाठ्यक्रम कॉलेज कैडर के लिए है और यही पाठ्यक्रम जो स्कूल कैडर के लेक्चरर हैं उनकी 69 जो पोस्ट निकाली है मेवात कैडर की, उनके लिए भी सेम पाठ्यक्रम है। सेम पाठ्यक्रम है और सेम पेपर पैटर्न है। तो इस तरह से हम एक बार इस पाठ्यक्रम को देखेंगे और उसके बाद हम पेपर के संभावित या पेपर के प्रारूप पर चर्चा करेंगे कि पेपर कैसे किस तरह से आ सकता है, और फिर हम चर्चा करेंगे कि इस पेपर को कैसे सोल्व, इस तरह का यदि पेपर आता है तो हम इसको कैसे सोल्व करते हैं। तो पाठ्यक्रम पर चर्चा करें, कक्षा को शुरू करें उससे पहले देखिए, ये जो पेपर ले रहा है निश्चित रूप से किसी भी भाषा का यदि पेपर परीक्षा लेनी है तो निश्चित रूप से ऐसे ही होनी चाहिए। अर्थात ये दो पेपर हो रहे हैं। मुझे खूब अच्छे से याद है कि डीएसएसबी टीजीटी पीजीटी के लिए जो वैकेंसीज फिल करता था अपनी, तो वो ऐसे ही पेपर लेते थे कि फर्स्ट पेपर केवल क्वालिफाई करना होता था और सेकंड पेपर होता था उससे मेरिट बनती थी, और सेकंड पेपर ऐसे ही व्याख्यात्मक लिखित होता था। खूब याद है मुझे कि 10 प्रश्न करने होते थे, उसमें 20-20 नंबर के 10 प्रश्न होते थे। तो ऐसे प्रश्नों को करने के लिए, जैसे अब हमारे पास ये दूसरा पेपर आ रहा है, 15 प्रश्न करने हैं, तो इन प्रश्नों को करने के लिए क्या तरीका अपनाया जाए, कैसे ऐसे प्रश्नों को किया जाए और संस्कृत माध्यम से कैसे ये प्रश्न सोल्व होंगे, कैसे हम पूरे कर पाएंगे, कहां से कैसे हम याद करेंगे, कैसे तैयारी करेंगे, पूरी चर्चा करेंगे। तो देखते हैं एक बार हम पाठ्यक्रम को। सिलेबस, असिस्टेंट प्रोफेसर कॉलेज कैडर, तो संस्कृत का ये पाठ्यक्रम है। सर्वप्रथम वैदिक साहित्य, वेदों का काल, मैक्स मुलर, ए बेबर, जैकोबी, बाल गंगाधर तिलक, ये सब आप लोगों के लिए सुपरिचित पाठ्यक्रम है क्योंकि हूबहू नेट वाला पाठ्यक्रम है। एम विंटर नीड्स, भारतीय परंपरागत विचार। तो जस्ट फॉर्मेलिटी है इसको पढ़ना, लेकिन फटाफट इसको पढ़ के मैं आगे की चर्चा कर रहा हूं। संहिता साहित्य, संवाद सूक्त, पुरुरवा उर्वशी, यम यमी, शर्मापणि, विश्वामित्र नदी। ब्राह्मण साहित्य, आरण्यक साहित्य, वेदांग, शिक्षा, कल्प, व्याकरण, निरुक्त, छंद और ज्योतिष। सूक्तों का अध्ययन है अग्नि, वरुण, सूर्य, इंद्र, उषस, पर्जन्य, अक्ष, ज्ञान, पुरुष, हिरण्यगर्भ, वाक और नासदीय। इसी तरह से ब्राह्मण साहित्य है, उपनिषद साहित्य है, वैदिक व्याकरण, निरुक्त एवं व्याख्या पद्धति, ऋक ऋक प्रातिशाख्य है। ऋक प्रातिशाख्य की परिभाषाएं समानाक्षर, संध्याक्षर, अघोष, तोष्म, स्वर भक्ति, रक्त संयोग, प्रगृह्य, रिफित आदि। निरुक्त अध्याय प्रथम और द्वितीय, 4 पद, नाम विचार, आख्यात, उपसर्गों का अर्थ, निपात की श्रेणियां, निपात की कोटियां, निरुक्त अध्ययन के प्रयोजन, निर्वचन के सिद्धांत और कुछ शब्दों की व्युत्पत्ति जिसको हम निर्वचन कहते हैं। आचार्य, वीर, हृद, गो, समुद्र, वृत्र, आदित्य, उषस, मेष, वाक इत्यादि। निरुक्त अध्याय 7 दैवत कांड, वैदिक स्वर, उदात्त, अनुदात्त और स्वरित, वैदिक व्याख्या पद्धति, प्राचीन एवं अर्वाचीन। प्रमुख भारतीय दर्शनों का सामान्य परिचय।
प्रमाण मीमांसा, तत्व मीमांसा, आचार मीमांसा, चारवाक, जैन, बौद्ध, न्याय, सांख्य, योग, न्याय, वैशेषिक मीमांसा के संदर्भ में उससे आगे बढ़ रहे हैं तो दर्शन साहित्य का विशिष्ट अध्ययन, ईश्वर कृष्ण की सांख्यकारिका, इसके अंतर्गत ये बता रहा है सत्कार्यवाद, पुरुष स्वरूप, प्रकृति स्वरूप, सृष्टि क्रम, प्रत्यय सर्ग और कैवल्य। तो आज की कक्षा में थोड़ी सी जानकारी मैं और भी दे दूं कि आज की कक्षा में हम सांख्य दर्शन के बारे में विशेष रूप से चर्चा करेंगे संस्कृत माध्यम से। चलिए, वेदांत सार है सदानंद का, अनुबंध चतुष्टय, अज्ञान, अध्यारोप, अपवाद, लिंग शरीरोत्पत्ति, पंचीकरण, विवर्त, महावाक्य और जीवन मुक्ति, अन्नम भट्ट का तर्क संग्रह और केशव मिश्र की तर्क भाषा। इसके अंतर्गत पदार्थ, करण, प्रमाण, प्रत्यक्ष, अनुमान, उपमान और शब्द, प्रामाण्यवाद और प्रमेय, लोगाक्षी भास्कर का अर्थ संग्रह, पतंजलि योग सूत्र, व्यास भाष्य सहित, चित्त भूमि, चित्त वृत्तियां, ईश्वर का स्वरूप, योगांग, समाधि, कैवल्य, बादरायण ब्रह्म सूत्र, विश्वनाथ पंचानन न्याय सिद्धांत मुक्तावली का अनुमान खंड और सर्वदर्शन संग्रह से जैन मत और बौद्ध मत। इसके साथ साथ व्याकरण एवं भाषा विज्ञान, सामान्य परिचय, पाणिनि, कात्यायन, पतंजलि, भर्तृहरि, वाम जयादित्य, भट्टोजी दीक्षित, नागेश भट्ट, जैनेन्द्र, कैयट, शाक्टायन, हेमचंद्र सूरी, सारस्वत व्याकरणकार और पाणिनीय शिक्षा, भाषा विज्ञान, भाषा की परिभाषा, भाषा का वर्गीकरण, आकृति मूलक एवं पारिवारिक, ध्वनियों का वर्गीकरण, स्पर्श, संघर्षी, अर्ध स्वर, स्वर, संस्कृत ध्वनियों के विशेष संदर्भ में, मानवीय ध्वनि यंत्र, ध्वनि परिवर्तन के कारण, ध्वनि नियम, ग्रिम, ग्रासमान और बर्नर, अर्थ परिवर्तन की दिशाएं एवं कारण, वाक्य का लक्षण व भेद, भारोपीय परिवार का सामान्य परिचय, वैदिक संस्कृत एवं लौकिक संस्कृत में अंतर, भाषा तथा वाक् में अंतर, भाषा तथा बोली में अंतर। इसी तरह से छठी इकाई जब शुरू होती है तो व्याकरण का विशिष्ट अध्ययन, परिभाषाएं, संहिता, संयोग, गुण, वृद्धि, प्रातिपदिक, नदी, घी, उपधा, अपृक्त, गति, पद, विभाषा, सवर्ण, टी, प्रगृह्य, सर्वनाम स्थान, भ, सर्वनाम और निष्ठा, ये परिभाषाएं हैं। संधि, अपसंधि, हल, विसर्ग संधि, यह लघु सिद्धांत कौमुदी के अनुसार। सुबंत में अजंत, राम, सर्व, त्रिशुलिंगेशु, विश्वपा, हरि, त्रि, सखी, सुधी, गुरु, पितृ, गौ, रमा, मति, नदी, धेनु, मातृ, ज्ञानवारी, मधु, हलंत। तो इस तरह से ये शब्द हैं। और समास, तद्धित, तिङंत, प्रत्ययांत, कृदंत, स्त्री प्रत्यय, कारक प्रकरण, परस्मय पद एवं आत्मनेपद विधान, महाभाष्य का पस्पसानिक, वाक्यपदीयम, ब्रह्मकांड। तो एक एक अक्षर मैं इसलिए नहीं बोल रहा हूं कि ये पाठ्यक्रम सर्वविदित है, इस पर ज्यादा समय न लगा के संस्कृत साहित्य, काव्य शास्त्र एवं छंद परिचय, निम्नलिखित का सामान्य परिचय, ये भास, अश्व घोष, कालिदास, शूद्रक, विशाखादत्त, भारवी, माघ, हर्ष, बाण, भट्ट, दंडी, भवभूति, भट्टनारायण इत्यादि। इसी के साथ साथ निम्नलिखित का विशिष्ट अध्ययन, पद्य में पढ़ेंगे बुद्ध चरितम, रघुवंशम, किरातार्जुनियम, इनके प्रथम प्रथम सर्ग हैं। शिशुपालवध और नैषधीय चरितम, सबके प्रथम सर्ग हैं। नाट्य, स्वप्नवासवदत्तम, अभिजान, शाकुंतलम, वेणी संहारम, मुद्रा राक्षसम, उत्तर रामचरितम, रत्नावली, मृच्छकटिकम। तो देखिए, जब हम पाठ्यक्रम देख रहे हैं तो पाठ्यक्रम पढ़ना जितना जरूरी है, उसी के साथ साथ इसको हम कैसे करें, एक बार इस पर चर्चा हम जरूर संक्षेप कर लेते हैं। जैसे ये प्रथम इकाई है, वेदों का काल, संहिता, साहित्य, तो इसको एक बार डाटाबेस है, इस पर भी मैं चर्चा करूंगा कि इसको संस्कृत में कैसे, वो जब पेपर का प्रारूप हमारे सामने होगा तो संस्कृत में कैसे वो स्पष्ट हो जाएगा। तो संस्कृत में कैसे का ये भी एक है कि सब कुछ को हम संस्कृत माध्यम से ही पढ़ें। संस्कृत माध्यमेन एव यदा वयं पठिष्यामः
तदा सर्वम् अवगतम् प्रथमवारं न भविष्यति नास्ति चिंता अस्माभिः पुनः पुनः पौनः पुण्येन यदा वयं पठिष्यामः यदा वयं श्रवणमपि संस्कृतेन एव करिष्यामः तदा अवश्यमेव विषयः अव विषयम् अवगन्तुं वयं पारयिष्यामः। अतः वेदानां कालः इत्यस्मिन् विषये सूक्तानां विषये सर्वविध यत्किमपि विषयः अत्र अङ्गीकृतः तस्य तस्य विषये यदा वयं संस्कृतेन पठामः संस्कृतमाध्यमेन एव वयं श्रोष्यामः तदा सर्वम् अवगतं भविष्यति। तर्हि एतत् यत् इकाई प्रथमाया इकाई तत्तु केवलं पुनः पुनः पठनेन एव सर्वम् अवगतं भविष्यति। नास्ति अत्र विशेष अवगमनस्य कापि विशेषता यत् अवगमनं भवति न वा इति नास्ति चिंता। अतः द्वितीया इकाई अत्र अस्माभिः पठनीयं ऋग्वेदः सूक्तादि सूक्त विषये अस्माभिः पठनीयमस्ति। तर्हि एतेषाम् अर्थविषये मंत्रादिकं यत् किमपि अस्ति तेषाम् अर्थावगमः संस्कृतमाध्यमेन वयं कुर्मः चेत् नास्ति कापि समस्या अस्माकं कृते। यदि वयं संस्कृतमाध्यमेन एव एतेषां मन्त्राणाम् अर्थं ज्ञास्यामः एकवारं तु समस्या भवितुं शक्ष्यति, एकवारं तु समस्या भवितुं शक्नोति, परं द्विवारं त्रिवारं चतुर्वारं यदा वयं पठिष्यामः तदा आनन्दः अपि आयास्यति। इतोपि तत्र धारा प्रवाह रूपेण लेखनीयं परीक्षायां तत्र नास्ति अवकाशः विचाराय अपि विचारं कर्तुमपि नास्ति अवकाशः। यदि वयं विचारयितुं तत्र स्थास्यामः तर्हि अस्माकं समयः नष्टः भविष्यति, परीक्षा च अपूर्णा भविष्यति न तु पूर्णा। एकः वा द्वयं वा प्रश्नः अवशिष्टः भविष्यति तदस्माकं कृते हानिः। अतः अस्माभिः संस्कृतमाध्यमेन मंत्राणाम् अर्थावगमनस्य अभ्यासः करणीयः। एवमेव अस्माभिः यदा अग्रिमः यः विषयः निरुक्तपठनमस्ति अथवा व्याकरण विषये उपनिषद साहित्य ब्राह्मण साहित्य विषये यत्किमपि पठनीयं तत् संस्कृतमाध्यमेन पौनःपुन्येन वारं वारं पठनीयं। वारं वारं पठनेन अवगमन क्षमता वर्धिष्यति। इतोपि अनुवादस्य अभ्यासः करणीयः। तत्कृते अस्माकं पार्श्वे आचार्य कपिलदेव द्विवेदीकृत रचनानुवाद कौमुदी उपलब्धा अस्ति। तत्र प्रारंभिक यत् अस्ति कौमुदी प्रारंभिका तस्याः अपि च षष्ठी अभ्यासयुक्ता मध्यमस्तरीया या रचनानुवाद कौमुदी तस्याः अपि पौनःपुन्येन अस्माभिः अभ्यासः करणीयः। तेन अभ्यासेन अस्माकं संस्कृते गतिः भविष्यति। नास्ति अत्र कोऽपि संशयः लेशमात्रमपि न सन्देहः। अतः अग्रे वयं सरामः तर्हि सांख्यकारिका वेदान्तसारः अर्थसंग्रह तर्कसंग्रह इत्यादि ग्रंथानां विषये यदि वयं चर्चां कुर्मः तर्हि तदपि यद्यपि अस्माकम् अभ्यासः हिंदी माध्यमस्य अस्ति, यतोहि वयं हिंदी भाषाभाषिणः। कथं हिंदी भाषाभाषिणः? वयं तु साक्षात् हरियाणवी जनाः, लठमार जनाः वयं स्मः। परं तथापि यदा रज्जोः पौनःपुन्येन गमनागमनेन पाषाणे अपि चिह्नं भवति, तद्वदेव अस्माकं बुद्धौ अपि पुनः पुनः पठनेन विषयस्य अवगमनं भविष्यति। न अत्र हीनभावः अस्माभिः स्वीकरणीयः यत् वयं हरियाणवी जनाः न संस्कृतं ज्ञातुं शक्ष्यामः। अहमपि हरियाणवी जनः अस्मि, गामडु अहमस्मि, न केवलं हरियाणवी अपि तु गामडु अस्मि। तथापि संस्कृतं वक्तुं प्रयासरतः अस्मि, संस्कृतं वक्तुम् इच्छामि। इच्छा अस्ति चेत् वदामि। विषयस्य अवगमनं तु अस्माभिः करणीयमेव, साक्षात् संस्कृतमाध्यमेन तदपि करणीयम्।
एवमेव विषयः अस्माकं बुद्धौ स्यात्, तदपि संस्कृत माध्यमेन स्यात्। न तो परीक्षायां तत्र विचारः करणीयः यत् किं लेखनीयं, कथं लेखनीयं, हिंदी भाषायां तु मस्तिष्के अस्ति, संस्कृतेन कथं लेखनीयम् इति विचारः न करणीयः, अपि तु साक्षात् संस्कृतेन एव अस्माकं मस्तिष्के विचाराः स्युः, तदा वयं परीक्षां पूर्णां कर्तुं शक्ष्यामः। अस्तु, अग्रे सरामः। व्याकरणस्य विशिष्टम् अध्ययनं, परिभाषाः अस्माभिः पठिताः। एतत् अस्ति पद्यं बुद्धचरितं रघुवंशं किरातार्जुनीयम्, एकवारम् अस्माभिः पठितम् एतत्। परं पश्यामः यथा बुद्धचरितम् अस्ति, बुद्धचरितविषये अस्माभिः किं करणीयं? सर्वप्रथमं तस्यापि ग्रन्थस्य 20, 30 वा यत् ये बिन्दवः सन्ति ते बिन्दवः अस्माभिः सम्यक् स्मर्तव्याः। यथा कः अस्य लेखकः, केषु विभागेषु विभक्तः ग्रन्थोऽयं, यथा अंकेषु वा उल्लासेषु वा, एवमेव कीदृशं कः अस्मिन् छन्दः मुख्यतया प्रयुक्तः, एवमेव अस्माकं प्रथम यत् पद्यमस्ति तस्मिन् कः छन्दः, कः अलङ्कारः, इत्युक्ते मंगलाचरणं कथं कीदृशमस्ति मंगलाचरणम् इत्यादि ये विषयाः ते 20 वा 30 वा बिन्दुषु आयान्ति। ते बिन्दवः अस्माभिः स्मर्तव्याः। इतोपि सम्पूर्णम् आहत्य यथा अद्य वयं सांख्यदर्शनविषये पठिष्यामः तत् एतस्य उद्धरणरूपमेव अस्ति। संपूर्णं विषयम् आहत्य अस्माभिः एका बुद्धौ एका संरचना स्थापनीया। तया संरचनया एव अस्माभिः परीक्षायां कार्यं करणीयम्। तया संरचनया माध्यमेन, तस्याः संरचनायाः माध्यमेन वयं सर्वं बुद्धचरितादिकं, रघुवंशं, किरातार्जुनीयम् इत्यादिकं यत्किमपि अस्ति तत्सर्वं कर्तुं शक्ष्यामः। इतोपि अग्रे वयं सरामः। ध्वन्यालोकः इत्यादिकं यत्किमपि सामान्यं परिचयं, रामायणं, महाभारतं, पुराणं च। तर्हि एवमेव अग्रे वयं पठामः, तत् स्पष्टं भविष्यति। कौटिल्य अर्थशास्त्रं, मनुस्मृतिः, याज्ञवल्क्यस्मृतिः इत्थमेव। इदानीं वयं पाठ्यक्रमचर्चा अनन्तरं वयं पश्यामः प्रश्नपत्र प्रारूपम्। एतत् केवलं प्रारूपमात्रं, न तु साक्षात् प्रश्नपत्रम्। अतः पठामः। आहत्य 5 प्रश्नानाम् उत्तराणि दातव्यानि। सर्वेषां प्रश्नानाम् अंकाः खलु समानः। प्रश्नसंख्या प्रथमः अनिवार्यः। प्रथमखण्डतः द्वितीयखण्डतः च प्रश्नद्वयं करणीयम्। प्रथमखण्डतः प्रश्नद्वयं, द्वितीयखण्डतः अपि प्रश्नौ 2 करणीयौ। खण्डशः उत्तराणि एकशः एव दातव्यानि। अत्र यद्यपि हिंदी माध्यमेन लिखितमस्ति, परं भवन्तः चिन्तयन्तु यत् यथा आदिष्टं, यथा पाठ्यक्रमः निर्दिष्टः तदनुगुणं यदि वयं चलामः चेत् निश्चितरूपेण संस्कृतमाध्यमेन सर्वं भवितुं शक्नोति। यतोहि परीक्षा आयोजकाः इच्छन्ति यत् ये अस्माकं प्राध्यापकाः भवेयुः ते संस्कृत पठने, संस्कृत श्रवणे दक्षाः स्युः, संस्कृत वाचने, संस्कृत लेखने दक्षाः स्युः। तदर्थं ते निश्चयेन संस्कृत माध्यमेन एव प्रश्नपत्रं दद्युः इति वयम् आशां कुर्मः। तस्मात् संस्कृत माध्यमेन एव अहम् इदानीं वदन् अस्मि। यतोहि तेपि इच्छन्ति यत् अस्माकं ये प्राध्यापकाः स्युः ते अधिकाधिकं संस्कृतं शृणुयुः, अधिकाधिकं संस्कृतं वदेयुः, अधिकाधिकं संस्कृतं पठेयुः। तस्मात् अस्माभिः संस्कृतस्य अभ्यासः करणीयः। तदनुगुणमेव अहं संस्कृतमाध्यमेन वदन् अस्मि। निम्नलिखितेषु
केचन चत्वारः प्रश्नाः समाधेयाः। अत्र वयं पश्यामः यत् प्रथमः प्रश्नः अनिवार्यः इत्युक्ते प्रथमप्रश्नान्तर्गतम् अत्र मन्ये 8 प्रश्नाः सन्ति। आम्, प्रथम प्रश्नान्तर्गतम् अत्र सन्ति अ इ इत्यादिकं 4। अस्तु, चलामः। निम्नलिखितेषु संस्कृतेन सूत्रोल्लेखपूर्वकं विग्रह प्रदर्शन सहितं समासनाम विलिख्यताम्। इत्युक्ते अत्र कार्यद्वयं करणीयम्। एकं तु समासस्य विग्रह करणीयः, समास विग्रह करणीयः। द्वितीयं च समासनाम लेखनीयम्। नीलोत्पलम्, अतिहिमम्, तीर्थकाकः, जंचगुः, सुंदरवचूकः। नीलोत्पलम् इत्युक्ते अत्र कः समासः, अस्य विग्रहं च किम्? समास नाम लेखनीयं, विग्रहं च लेखनीयम्। द्वितीयः प्रश्नः भारतीय संस्कृतौ गुरुकुल शिक्षा परंपरायाः स्वरूपं प्रतिपादयत। इत्युक्ते अत्र टिप्पणी मात्रं लेखनीयम्। सार्ध 7 अंकाः निर्धारिताः, तदनुगुणमेव अस्माभिः कार्यं करणीयम्। संस्कृत माध्यमेन गुरुकुल शिक्षा परंपरायाः स्वरूपम् अत्र प्रतिपादनीयम्। यत्र गुरुकुले अस्माकं शिक्षा कथं भवति स्म, कतिवर्षीयः बालः पठनाय गुरुकुलं प्रति गच्छति स्म, तत्र गत्वा सर्वप्रथमं कः संस्कारः भवति स्म, कथं तत्र केवलं हॉस्टल इत्यादि व्यवस्था आसीत् वा, आसीदेव, तर्हि अस्माभिः तादृशं तत्र सर्वं लेखनीयम्। कदाचित् किं भवति, अस्माभिः यत् स्मृतिपथे वयं यत् स्मृतवन्तः तत् मस्तिष्के नास्ति, परं चिन्ता नास्ति। अस्माकम् आत्मविश्वासः स्यात्, अस्माकं बुद्धौ विचारः स्युः यत् गुरुकुल शिक्षा परंपरा इत्युक्ते किं? गुरुकुल शिक्षा परंपरा आसीत् 7, 8, 6, 5 वा वर्षीयः बालः गुरुकुलं प्रति गच्छति स्म, तत्र यज्ञोपवीत संस्कारः भवति स्म, पश्चात् शिक्षारम्भः भवति स्म, तत्र एव विद्यार्थी निवासं करोति स्म, तत्रैव भोजनं भवति, तत्रैव अध्ययनं भवति। 25 वर्षीयः बालः ब्रह्मचर्य जीवनं परिपूर्णं कृत्वा गुरोः आज्ञां स्वीकृत्य गुरुदक्षिणां प्रदाय गृहस्थाश्रमं प्रति प्रत्यागच्छति स्म। तर्हि गुरुकुल शिक्षा परंपरा इत्यस्य उपरि अस्माभिः लेखनीयम्। अग्रिमः प्रश्नः अधोलिखितेषु वाक्येषु वाच्यपरिवर्तनं विधीयताम्। रामो ग्रामं गच्छति, मया रामायणमपाठि, सः ग्रामात् धेनुम् आनयेत्, अस्माभिः दुग्धं पीतं, श्रीकृष्णेन कंसो हतः। तर्हि एतेषां वाक्यानां वाच्यपरिवर्तनं करणीयम्। यदि कर्तृवाच्ये तर्हि कर्मवाच्यं भाववाच्यं वा, यदि कर्मवाच्ये भाववाच्ये वा तर्हि कर्तृवाच्ये करणीयम्। रामो ग्रामं गच्छति, रामेण ग्रामः गम्यते। इत्थमेव सर्वेषां वाक्यानां वाच्यपरिवर्तनम् अस्माभिः करणीयम्। अस्तु, अग्रे निम्नलिखितेषु कयोश्चित् द्वयोः संदर्भ निर्देशपूर्वकं व्याख्या विधीयताम्। इत्युक्ते द्वयोः श्लोकयोः व्याख्या अस्माभिः करणीया। 3 श्लोकाः दत्ताः, त्रिषु श्लोकेषु श्लोकद्वयं व्याख्यातं, द्वयोः श्लोकयोः अस्माभिः व्याख्या करणीया। तदापि संदर्भ निर्देशपूर्वकम्, यत् कुतः अयं श्लोकः, कस्मात् ग्रन्थात् गृहीतः, कः अस्य लेखकः इत्यादि सर्वम् अस्माभिः लेखनीयम्। तर्हि व्याख्या अस्माभिः करणीया। कुर्वन्नेवेह कर्माणि जिजीविषेत् शतं समः, एवं त्वयि नन्यथेतोऽस्ति, न कर्म लिप्यते नरः। इह एव कर्माणि कुर्वन्, इह अस्मिन् संसारे अस्मिन् जगति कर्माणि कुर्वन्
स्वकर्तव्यानि निर्वहन् इह एव अस्मिन् जगति एव इत्युक्ते अत्र एव अस्यां धरायाम् एव अस्मिन् जीवने एव अस्मिन् लोके एव इह इत्युक्ते अस्मिन् लोके एव अस्मिन् जगति एव कर्माणि कुर्वन् स्वकर्तव्य कर्माणि कुर्वन् स्वकर्तव्य कर्माणि निर्वहन् स्वकर्तव्य कार्यं कुर्वन् शतं समाः शतवर्षाणि यावत् जिजीविषेत् जीवनस्य कामनां कुर्यात् अहं जीवितुम् इच्छामि अहं 100 वर्षाणि यावत् जीवितुम् इच्छामि तर्हि एषः एव उपदेशः अत्र दत्तः यत् अस्मिन् जगति एव स्वकर्तव्यकर्माणि कुर्वन् नरः 100 समाः जीवनस्य कामनां कुर्यात् 100 समाः जीवितुम् इच्छन् 100 समाः जीवेत् इति इच्छां कुर्यात् एवं त्वयि नान्यथेतोऽस्ति न कर्म लिप्यते नरः एवं प्रकारेण कथ्यते अत्र यत् एवं प्रकारेण कर्म कुर्वन् स्वकर्तव्य कर्माणि कुर्वन् यदि मानवः जीवितुम् इच्छति तर्हि कर्मसु यः लेपः कर्माणां यः लेपः तत्र नरः न लिप्यते न लिपायमानः भवति तत्र न जगत् यत् अस्ति यत् कथ्यते यत् संन्यासे सर्वदा सुखम दुःखालयं जगदिदं तो अस्मिन् अस्य जगतः यत् दुःखं तस्मिन् दुःखे अस्य जगतः यत् सुखं तस्मिन् सुखे नरः न लिपायमानः भवति इत्थम् अस्माभिः व्याख्या करणीया इतोपि किं भवति यदि अंकः अधिकः पृष्ठः अधिकः परिपूरणीयः तदवस्थायाम् अस्माभिः किं करणीयं भवति यत् एकवारं व्याख्या कृता पुनः पुनः व्याख्यायते तदपि सा एव व्याख्या लिखिता पुनः किं विस्तारीक्रियते तदपि तदेव मेटीरियलम् इत्यादिकं तत्र स्थापितम् इतोपि पुनः पुनः विस्तारीक्रियते पुनः व्याख्यायते पुनः स्पष्टीक्रियते एवं एवं कृत्वा यदि कदाचित् अस्माकं पार्श्वे प्रश्नः अस्ति 20 अंकात्मकः परम् उत्तरदानाय तु एकः एव श्लोकः तर्हि विधिरयं स्वीकरणीयः यत् पुनः व्याख्यायते पुनः विस्तारीक्रियते स्पष्टीक्रियते एवमेवं कृत्वा एवमेव यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ सम दुःख सुखं धीरं स्मृतत्वाय कल्पते सर्वर्तुकुसुमैरम्यैर् फलवद्भिश्च पादपै पुष्पितानाम् अशोकानां श्रिया सूर्योदय प्रभां प्रदीप्तामिव तत्रस्थो मारुतिः समुदैक्षत निष्पत्र शाखां विहगै क्रियमाणाम् इवासकृत् एवं अस्माभिः व्याख्या करणीया वर्तते एकस्य श्लोकस्य किंचित् किंचित् व्याख्या मया उक्ता इदानीं वयम् अग्रे पश्यामः निम्नलिखित अवतरणाधारितं ये प्रश्नाः दत्ताः ते खलु उत्तरणीयाः संस्कृतेन तर्हि अत्र मन्ये कादम्बर्याः गद्योऽयं यौवनारंभे च प्रायः शास्त्रजल प्रक्षालन निर्मलापि कालुष्यमुपयाति बुद्धि यौवनारंभे युवावस्थायाः आरंभकाले च प्रायः शास्त्रजल प्रक्षालन निर्मलापि प्रायः सामान्यतया शास्त्रस्य यत् जलं तेन यत् प्रक्षालनं तेन प्रक्षालनेन अपि या निर्मला बुद्धि सापि कालुष्यमुपयाति कालुष्यम आपनोति यतो हि युवावस्थायाः कुप्रभावः अनुज्जित धवलतापि सरागैव भवति यूनां दृष्टिः अनुज्जित धवलतापि इत्युक्ते धवलतां न त्यक्तापि धवलतां स्वीकृत्य अपि धवलता सहितापि शुभ्रता युक्तापि सरागा एव भवति यूनां दृष्टिः यूनां हरियाणव्याम् अनुवादं करोमि चेत् जवानानां है ना युवकानां युवतीनां दृष्टिः धवलता अपि धवलताम् अपरित्यक्ता अपि रागयुक्ता एव भवति अपहरति च वात्येव शुष्कपत्रं समुद्भूतरजो भ्रान्तिरति दूरम् आत्मेच्छया यौवन समये पुरुषं प्रकृतिः
यौवन समये यौवन काले पुरुषम प्रकृति किम करोति अपहरति। प्रकृति ही पुरुषस्य अपहरणं करोति कदा यौवन समये। कथम अपहरति यथा शुष्कपत्रं वायुः यथा शुष्कपत्रं बम्बूळिया हरियाणव्यां कथयन्ति बम्बूळिया है ना झंझावातः यथा शुष्कपत्रं झंझावातः अपहरति तथैव प्रकृति ही यौवन समये पुरुषम अपहरति। इत्थमस्माभिः अस्य प्रथमम् अर्थः अवगमनीयः। यदि अर्थावगमनं न भवति वयं पश्यामः यार एतत्तु बहु कठिनं वर्तते कथं वयम् अर्थं ज्ञास्यामः अर्थावबोधः तु भविष्यति एव न। एवमपि यदि अस्ति तदपि तथापि अस्माभिः पठनीयम् एकवारं द्विवारं त्रिवारं। यदा वयं द्विवारं पठिष्यामः तदा अर्ध अर्थावबोध भविष्यति निश्चयेन। 50% अर्थावबोध निश्चयेन भविष्यति। एतदवस्था तु तस्य वर्तते यस्य विषये वयं किमपि न जानीमः। तत्र अस्माकं 50% अवस्थां वयं तत्र प्राप्स्यामः तस्मिन् विषये। अतः अस्माभिः द्विवारं त्रिवारं वा गद्यांशः पद्यांशः वा पठनीयः। पश्चात् प्रश्नः पठनीयः कदा बुद्धिः कालुष्यमुपयाति। बुद्धिः वयं पश्यामः बुद्धिः अत्र अस्ति बुद्धिः कालुष्यम् उपयाति कालुष्यम् उपयाति कदा कदा इत्युक्ते कस्मिन् काले। तर्हि अत्र सप्तम्यन्तं पदं यौवनारम्भे। तर्हि अस्माकम् उत्तरं भविष्यति यौवनारम्भे। कदा बुद्धिः कालुष्यम् उपयाति यौवनारम्भे बुद्धिः कालुष्यम् उपयाति। एवमेव इत्थमेव अस्माभिः प्रश्नानाम् उत्तराणि चेतव्यानि। यतोहि अहं सर्वं प्रश्नपत्रम् अत्र अस्यां कक्षायां न वदामि यतोहि अति विस्तृता कक्षा भविष्यति। तस्मात् इत्थम् अस्माभिः वारं वारं पठनीयं पश्चात् प्रश्नाः पठनीयाः तदनुगुणम् अस्माभिः उत्तराणि दातव्यानि। अग्रे सरामः। निम्नलिखित अवतरणस्य संस्कृतानुवादः विधेयः। निम्नलिखित अवतरण का संस्कृत में अनुवाद कीजिए। हाँ पश्यन्तु मित्राणि साक्षात् अनुवादः प्रदत्तः। तदवस्थायां यदि वयम् अभ्यासं कुर्मः रचनानुवाद कौमुद्याः प्रारंभिक स्तरस्य मध्यम स्तरस्य यदि वयम् अभ्यासं कुर्मः तर्हि सरलतया वयम् एतादृक् कार्यं सहजतया कर्तुं पारयिष्यामः। अत्र अंकः तु दूरः अंकस्य अंशमात्रमपि अस्माकं हानिः भवितुं न शक्नोति यदि अस्माकं अनुवादस्य सम्यक् अभ्यासः अस्ति। कहा जाता है कि कथ्यते यत् कि श्रीमद् भगवत गीता पर भिन्न भिन्न युगों में लिखी गई टीकाओं की संख्या 3000 से भी अधिक है। श्रीमद् भगवत गीतायाः उपरि भिन्न भिन्न युगेषु लिखितानां टीकानां संख्या लिखितानां टीका ग्रंथानां संख्या 3000 वर्तते। टीका का उद्देश्य मूल ग्रंथ के अर्थ को उदाहरणों द्वारा व्याख्यात करना होता है। टीका ग्रंथस्य उद्देश्यं मूल ग्रंथस्य अर्थान् उद्धरण ही व्याख्याकरणमेव भवति। एवं वयम् अनुवाद कार्यं कर्तुं शक्नुमः। इतोपि अहं पठामि। एक स्वाभाविक प्रश्न उठता है कि उन अनेक टीकाओं में कौन सी सर्वोत्तम है और विषय पर अधिक से अधिक प्रकाश डालती है। एक स्वाभाविक प्रश्न मनसि आयाति यत् उठता है इत्युक्ते किम क्या सो के उठता है क्या प्रश्न ना प्रश्न मन में पैदा होता है मन में आता है। तो एक स्वाभाविक प्रश्न मनसि आयाति यत् उन अनेक टीकाओं में तासु अनेकासु टीकासु का सर्वोत्तमा अस्ति। विषय पर अधिक से अधिक प्रकाश डालती है। विषयं च अधिकाधिकं स्पष्टीकरोति। का एतादृशी टीका या विषयम् अधिकाधिकं स्पष्टीकरोति।
इत्थम् अस्माभिः अनुवादकार्यं करणीयम्। तर्हि अग्रे वयं पश्यामः निम्नलिखितेषु एकस्मिन् विषये 50 शब्देषु निबन्धः लेखनीयः। गाव सर्वस्य मातरः, सर्वस्य मातरो गावः, गावः सर्वस्य मातरः। तर्हि अस्माभिः अस्मिन् विषये अस्माकं मस्तिष्के विचाराः स्युः यत् गावः धेनुः मातरः कथम्। अरे वयं पश्यामः कोटिवर्षाः कोटिशः कोटिकोटिवर्षाः व्यतीताः, वयं महिषी तु इदानीम् आगता, अस्माकं गौ एव माता आसीत्। माता तु वर्षपर्यन्तं, द्विवर्षपर्यन्तं, त्रिवर्षपर्यन्तं, 4 5 6 7 8 10 वर्ष, अधिकाधिकं मैक्सिमम 10 वर्ष, अधिकाधिकं 10 वर्षपर्यन्तं दुग्धं पाययति। परं गौ तु मृत्युपर्यन्तम् अस्मभ्यं दुग्धं ददाति। यदा वयं मृत्युं प्राप्स्यामः तदपि गौ तु दुग्धं ददाति एव। एतत् कार्यं न जाने कदा प्रारम्भः। कोटिवर्षाः कोटिशः वर्षेभ्यः पूर्वतः एव गौः दुग्धं ददाति। तर्हि अस्माभिः एतादृशाः विचाराः मस्तिष्के स्युः। किमपि लेखनीयम् अस्मिन् विषये। वस्तुतस्तु किमस्ति, परीक्षा आयोजकाः ये सन्ति ते इच्छन्ति यत् संस्कृत शब्दभण्डारः अस्माकं प्राध्यापकानां पार्श्वे स्युः। तेषां पार्श्वे संस्कृत शब्दभण्डारः अस्ति न वा, एतत् परीक्षणार्थमेव संस्कृतमाध्यमेन अस्माभिः उत्तराणि लेखनीयानि इति तैः निर्धारितम्। तर्हि अस्माकं मस्तिष्के विचाराः स्युः, तदनुगुणं तेषां विचाराणाम् अनुरूपमेव अस्माभिः लेखनीयं तत्सम्बन्धी विषयवस्तु। एवमेव बौद्धदर्शने निर्वाणस्वरूपं, काव्येषु नाटकं रम्यं, तत्र रम्या शकुन्तला, तत्रापि चतुर्थोऽङ्कः, तत्र श्लोकचतुष्टयम्। तर्हि अस्माभिः लेखनीयं। योगः कर्मसु कौशलम्, मीमांसा दर्शनस्य ये सिद्धान्तः तेषाम् उपरि लेखनीयम्। अग्रे भवभूतेः नाटकानां वैशिष्ट्यं प्रतिपादनीयम्। प्रशासन क्षेत्रे कौटिल्य अर्थशास्त्रस्य वैशिष्ट्यं लेखनीयम्। मृच्छकटिकम् एकं सामाजिकं रूपकम् इति कथनस्य पुष्टिः करणीया। उदाहरणसहितेन सोदाहरणा पुष्टिः करणीया। तर्हि एतदस्ति प्रश्नपत्रस्य प्रारूपम्। यदि एतादृशं प्रश्नपत्रमेव अस्माकं समक्षम् आयाति तर्हि वयं कथम् अस्य उत्तराणां लेखनकार्यं करिष्यामः इति अस्माकं मनसि निर्धारणं पूर्वमेव स्यात्। तत् कथं भवितुं शक्ष्यति, तत् कथं भविष्यति, तत् कथं सम्यक्तया भविष्यति, तत् कथं पूर्णं भविष्यति, पूर्णमपि शुद्धमपि कथं भविष्यति, तदैव भविष्यति यदा अस्माकं मस्तिष्के विचारः संस्कृते एव स्युः। संस्कृतमाध्यमेन एव अस्माकं मस्तिष्के विचारः यदा भविष्यन्ति तदा वयम् एतादृशं प्रश्नपत्रं सरलतया सहजतया कर्तुं पारयिष्यामः, न कोऽपि अस्मिन् विषये सन्देहः। अस्तु, इदानीं वयम् एकं विषयम् अङ्गीकृत्य यत् कथं विषयस्य तत्परता करणीया, यतोहि अस्यामेव कक्षायाम् अस्माभिः पाठ्यक्रमः अपि दृष्टः यत् किं किम् अस्ति। यथा सांख्यदर्शनम् अस्ति, यतोहि सांख्यदर्शनविषये वयम् इदानीं किञ्चित् चर्चां कुर्मः। तर्हि सांख्यस्य विषयम् एकवारं यदि पश्यामः, अस्माभिः पूर्वं दृष्टमपि यत् सांख्यदर्शनं यत् अस्ति तस्य किं किं विषयम् अत्र पाठ्यक्रमे स्वीकृतं। तर्हि एकवारं पश्यामः। मन्ये अत्र अस्ति सांख्यकारिका। सांख्यकारिकायां सत्कार्यवादः, पुरुषस्वरूप, प्रकृतिस्वरूप, सृष्टिक्रम, प्रत्ययसर्ग, कैवल्य। तर्हि अस्माभिः किं करणीयम्? एवं यथा सांख्यकारिका अस्ति तर्हि सांख्यदर्शनम् इत्युक्ते सांख्यदर्शनम् आधारीकृत्य अस्माभिः एकः प्रश्नः सिद्धः करणीयः, यस्मिन् सांख्यदर्शनस्य
इत्युक्ते एतस्य पाठ्यक्रमस्य सर्वस्वं यस्मिन् प्रश्ने स्युः स्यात् तादृशं प्रश्नं तादृशः प्रश्नः अस्माभिः सिद्धः करणीयः। एकः विषयः सिद्धः जातः, एवमेव सम्पूर्णः पाठ्यक्रमः तथैव अस्माभिः सिद्धताम् आपनीयः, सिद्धः करणीयः। तदा वयं परीक्षायां सफलतां प्रति आशान्वितः भवितुं शक्नुमः। तर्हि इदानीं कुर्मः चर्चां सांख्यदर्शन विषये। दर्शनशास्त्रं सांख्यदर्शनं पठिष्यामः, ततः पूर्वम् एकवारं दर्शनशास्त्र विषये पश्यामः। दर्शनशास्त्रं दर्शनम् इत्युक्ते किं? दृश् धातोः ल्युट् प्रत्यये कृते सति दर्शनमिति शब्दसिद्धिर्भवति। तर्हि दर्शनशास्त्रं दर्शन शब्दस्य व्युत्पत्तिलभ्यः अर्थः अस्ति दृश्यते अनेन इति दर्शनम्। दर्शन शब्दः यत् अस्ति, दर्शन शब्दस्य यः व्युत्पत्तिलब्धः व्युत्पत्त्या यत् प्राप्तः अर्थः अस्ति तदस्ति दृश्यते अनेन। दर्शनम् इत्युक्ते किं? दृश्यते अनेन इति दर्शनम्। तर्हि हिन्दीं प्रति न गमनीयम् अस्माभिः, संस्कृतं संस्कृतमाध्यमेन पठनीयं, तदैव वयं परीक्षाम् उत्तीर्णां कर्तुं शक्ष्यामः। कः पदार्थः दर्शनीयः? तर्हि दृश्यते अनेन इति दर्शनम्। कः पदार्थः दर्शनीयः? जिसके द्वारा देखा जाए वो दर्शन, दृश्यते अनेन इति दर्शनम्। तर्हि कः पदार्थः दर्शनीयः? सृष्टेः कारणं किम्? वयं कुतः आगतः? हम कहाँ से आए थे? कहाँ से आए हैं? वयं कुतः आगतः? वयं कुत्र गमिष्यामः? अस्माकं गमनं कुत्र भविष्यति? अस्माभिः कुत्र गमनीयम्? ईश्वरस्य स्वरूपं किम्? कीदृशं स्वरूपम् ईश्वरस्य? ईश्वरः कीदृशः अस्ति? ईश्वरः कुत्र वसति? ईश्वरस्य नासिका कीदृशी अस्ति? ईश्वरस्य शरीरम् अस्ति न वा? ईश्वरः साकारः वा निराकारः वा? आत्मनः स्वरूपं किम् अस्ति? अस्माकम् आत्मा यत् आत्मनः यत् स्वरूपं तत् कथम् अस्ति? साकारः अस्ति वा, निराकारः अस्ति वा, निर्गुणः अस्ति वा, गुणयुक्तः अस्ति वा, गुणरहितः अस्ति वा, सात्विकः अस्ति वा, तामसिकः अस्ति वा? कीदृशम् आत्मनः स्वरूपं किम् अस्ति? वस्तुनः सत्यभूतं तात्विकं स्वरूपं किम्? यत् वस्तु अस्ति, किमपि वस्तु अस्ति, तस्य वस्तुनः वास्तविकं सत्यभूतं तात्विकं च स्वरूपं किम्? इत्यादयः ये प्रश्नाः, इत्यादि प्रश्नानां समुचित उत्तर प्रदानं दर्शनस्य मुख्यं ध्येयं वर्तते। इत्यादयः ये प्रश्नाः सन्ति, ये उपरि आगताः। कः पदार्थः दर्शनीयः? सृष्टेः कारणं किम्? वयं कुतः आगताः? वयं कुत्र गमिष्यामः? ईश्वरस्य स्वरूपं कीदृशम्? आत्मनः स्वरूपं किम्? वस्तुनः सत्यभूतं तात्विकं स्वरूपं च किम्? इत्यादि प्रश्नानां समुचित उत्तर प्रदानं दर्शनस्य मुख्यं ध्येयं वर्तते। दर्शनशास्त्रस्य मुख्यं ध्येयं वर्तते इत्यादि प्रश्नानां समुचितम् उत्तर प्रदानम्। भारतीय दर्शनशास्त्रे अत्र वयं पठामः यत् दर्शनस्य मुख्यं ध्येयं दर्शनं। तर्हि इदानीं वयम् आगता भारतीयं दर्शनं। भारतीय दर्शनशास्त्रे प्रसिद्धं षड् दर्शनं किल। भारतीय दर्शनशास्त्रे षड् दर्शनं प्रसिद्धम्। किं किं दर्शनानां षड् दर्शनं प्रसिद्धम्? न्यायं, वैशेषिकं, सांख्यं, योगः, कर्म मीमांसा, ज्ञान मीमांसा इति षड् दर्शनं। तर्हि दर्शनानि षड्, संख्या षड् संख्याकानि दर्शनानि। तदापि एतेषां दर्शनानाम् एतेषां श्रेणीत्रयं मन्यते। श्रेणीत्रयं मन्यते। त्रिषु श्रेणीषु विभक्तं दर्शनशास्त्रम्। षड्दर्शनं श्रेणीत्रयम्। प्रथमं न्यायं वैशेषिकं च प्रथम श्रेणी, सांख्यं योगश्च, कर्म मीमांसा ज्ञान मीमांसा च। तर्हि श्रेणीत्रयं
प्रथमं न्यायं वैशेषिकं, सांख्यं योगश्च, कर्म मीमांसा, ज्ञान मीमांसा च। यद्यपि न्यायं वैशेषिकं च, यद्यपि एतयोः मध्ये विभिन्नता अस्त्येव, तथापि विशेष समानता। न्याये वैशेषिके च यद्यपि विभिन्नता तथापि विशेष समानता। तथैव सांख्ये योगे च विभिन्नता तथापि विशेष समानता। तथैव कर्म मीमांसायां ज्ञान मीमांसायां च विभिन्नता तथापि विशेष समानता। परस्परं विभिन्नतायाः सद्भावे अपि विशेष समानता एतेषु वर्तते। एतेषु विशेष समानता वर्तते। परस्परं विभिन्नतायाः सद्भावः अस्त्येव, तथापि विशेष समानता वर्तते। तर्हि अग्रे पठामः। अत्र वयं सांख्य दर्शनं पठिष्यामः। तर्हि तत् खलु सांख्य दर्शनं। भारतीय दर्शनेषु सांख्यम् अति प्राचीनं महत्वपूर्णं च मन्यते। यानि दर्शनानि, यानि भारतीय दर्शनानि, तेषु भारतीय दर्शनेषु सांख्य दर्शनम् अति प्राचीनं महत्वपूर्णं च मन्यते। कपिल मुनिः अस्य प्रवर्तकः स्वीक्रियते। सांख्य दर्शनस्य प्रवर्तकरूपेण कपिल मुनिः नाम स्वीक्रियते। अनेनैव दर्शनेन सर्वप्रथमं तत्त्वानां परिगणनं कृतम्। अनेनैव दर्शनेन इत्युक्ते सांख्य दर्शनेन एव सर्वप्रथमं तत्त्वानां परिगणनं कृतम्। एतेषां तत्त्वानां ज्ञानेन एव वयं मोक्षं प्रति अग्रे सरामः। एतानि यानि तत्त्वानि यानि सांख्ये परिगणितानि, तेषां तत्त्वानां यत् ज्ञानं, तेन ज्ञानेन एव वयं मोक्षं प्रति अग्रे सरामः, मोक्षं प्रति अग्रे गतिं प्राप्नुमः, मोक्षं प्रति गतिशीलः भवामः। तर्हि सांख्यस्य अर्थः विवेकज्ञानम् इति। सांख्यस्य अर्थः एव विवेकस्य ज्ञानं। सांख्यम् इज इक्वल टू विवेकज्ञानम्। सांख्यस्य अर्थः विवेकज्ञानम् इति। प्रकृति पुरुष विषयकम् अज्ञानमेव जगत्। किमपि अवगमनीयं चेत् वयं पश्यामः यत् जगत् किम्? प्रकृत्याः विषये, पुरुषस्य च विषये यत् अस्माकं मस्तिष्के अज्ञानम् अस्ति, तत् एव जगतः कारणम् अस्ति, इत्युक्ते तदेव जगदस्ति। तर्हि प्रकृति पुरुष विषयकम् अज्ञानमेव जगत्। जगत् किम् अस्ति? जगत् वस्तुतस्तु जगत् अस्ति एव न, केवलम् अज्ञान रूपम् अस्ति जगत्। प्रकृति विषये पुरुष विषये यत् अस्माकम् अज्ञानम् अस्ति, तदेव जगत् अस्ति। तर्हि प्रकृति विषयकं पुरुष विषयकं च यत् अज्ञानं, तदेव जगत्। तर्हि प्रकृति पुरुष विषयकम् अज्ञानमेव जगत्। यदा वयम् एतयोः विवेकम् अवगच्छामः, यदा वयम् एतयोः कयोः प्रकृति पुरुषयोः विवेकम् अवगच्छामः, वास्तविकं तथ्यं, वास्तविकं स्वरूपं यदि वयं जानीमः, यत् पुरुषः प्रकृत्याः भिन्नः स्वतन्त्रश्च अस्ति, पुरुषः प्रकृत्याः भिन्नः अस्ति, स्वतन्त्रः च अस्ति, तदा वयं मोक्षं प्राप्नुमः, तदा अस्माकं मोक्षं भवति। अस्य शरीरस्य अस्मिन् शरीरे अत्र धरायामेव भवति सति वयं मोक्षं प्राप्नुमः। मृत्योः पूर्वमेव वयं मोक्षं प्राप्नुमः। कथं? यदा वयं जानीमः, यदा अस्माकं विवेकं यदा वयं प्रकृति पुरुषयोः विवेकम् अवगच्छामः, यत् पुरुषः प्रकृत्याः भिन्नः अस्ति, पुरुषः स्वतन्त्रः अस्ति, तदा वयं मोक्षं प्राप्नुमः। अस्य विवेक ज्ञानस्य प्राधान्येन एव अस्य दर्शनस्य नाम सांख्यमिति ख्यातम्। अस्य विवेक ज्ञानस्य एव प्रधानता अस्ति अस्मिन् सांख्य दर्शने। तस्मादेव अस्मिन् दर्शने विवेक ज्ञानस्य एव प्रधानता अस्ति। तस्मादेव अस्य दर्शनस्य नाम सांख्यम् इति प्रसिद्धं जातं, ख्यातं जातं। तत्त्वद्वयमेव मौलिक रूपेण
सांख्य दर्शनम तत्वद्वयमेव स्वीकरोति। मौलिक रूपेण तत्वद्वयमेव द्वयम तत्वमेव स्वीकरोति सांख्यम। तस्मादेव तस्मादेव द्वैतवादी दर्शनम खलु सांख्यम। तस्मात् कारणातेव सांख्य दर्शनम द्वैतवादी दर्शनम कथ्यते। तत्वद्वयमेव मौलिक रूपेण स्वीकरणत्वात् द्वैतवादी दर्शनम खलु सांख्यम। सांख्यम तत्वद्वयमेव स्वीकरोति मौलिक रूपेण, तस्मात् कारणात् सांख्यम द्वैतवादी दर्शनम मन्यते, कथ्यते, स्वीक्रियते। तत्वद्वयम किम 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 तत्वम प्रकृतिः पुरुषः च। प्रकृतिः पुरुषश्चेति तत्वद्वयम् अस्ति। प्रथमं प्रकृतिः, अग्रिमं पुरुषः। अग्रिमः पुरुषः। प्रकृतिः पुरुषश्चेति तत्वद्वयम्। प्राचीन कालेन विचारधारा अति प्रभाविता सांख्य दर्शनेन। सांख्य दर्शनेन प्राचीना या विचारधारा अस्ति सा विचारधारा अति प्रभाविता, अत्यंत रूपेण प्रभाविता। तर्हि सामान्य भूमिका आसीत् सांख्य दर्शनस्य। इत्थं वयं सांख्य दर्शनस्य सामान्यां भूमिकां वयं दृष्टवन्तः। इदानीं पश्यामः प्रसिद्धः सांख्याचार्यः। सांख्य दर्शनस्य ये आचार्यः, किञ्चित् जलं पिबामि। मध्ये मध्ये यदि कापि शंका स्यात् तर्हि भवन्तः भवत्यस्य वक्तुं शक्ष्यन्ति। प्रसिद्धः सांख्याचार्यः वेदांत मिश्रितमासीत् उपनिषत्कालीनं सांख्यं। किम् आसीत्? आदौ यदा सांख्य दर्शनं यदा आसीत्, उपनिषत्काले यत् सांख्यम् आसीत्, उपनिषत्काले यत् सांख्य दर्शनम् आसीत्, तत् सांख्य दर्शनं वेदांत मिश्रितम् आसीत्। इत्युक्ते तस्मिन् सांख्य दर्शने वेदांत दर्शनमपि मिश्रितम् आसीत्। उपनिषत्कालीनं यत् सांख्य दर्शनम् आसीत्, उपनिषदां काले यत् सांख्य दर्शनम् आसीत्, तत् सांख्य दर्शनं वेदांत दर्शनेन मिश्रितम् आसीत्। सांख्यं ततः पृथक्कृत्य गौरवपूर्णे स्वतंत्र दर्शन पदे प्रतिस्थापनस्य श्रेयः कपिल मुनये एव जातम्। ततः तस्मात् स्थानात्, कस्मात्? वेदांत मिश्रित सांख्य दर्शनात्। सांख्य दर्शने यत् वेदांतं मिश्रितम् आसीत्, ततः तस्मात् स्थानात् तस्याः परिस्थित्याः सांख्यं पृथक्कृत्य, सांख्य दर्शनं वेदांत दर्शनतः पृथक्कृत्य गौरवपूर्णे स्वतंत्र दर्शन पदे, सांख्य दर्शनं स्वतंत्र दर्शन पदं दर्शन पद प्रापणस्य यत् श्रेयः तत् कपिल मुनये एव जातम्। ततः तस्याः परिस्थितेः सांख्यं पृथक्कृत्य, सांख्यं भिन्नीकृत्य गौरवपूर्णे स्वतंत्र दर्शन पदे, गौरवपूर्ण यत् स्वतंत्र दर्शन पद, स्वतंत्र रूपेण दर्शन पदे यत् स्थापितं सांख्यं दर्शनं, तस्य कार्यस्य श्रेयः कपिल मुनये एव जातम्। कपिल मुनिः एव तस्य श्रेयसः भागी अस्ति। अर्थात् कपिल मुनिना एव तादृशः प्रयासः कृतः येन सांख्य दर्शनं स्वतंत्र रूपेण दर्शन रूपे स्थापितं जातम्। अस्य पुनरुद्धाराय कपिल मुनिः तत्व समूहं सम्यक् निर्णीतवान्। अस्य दर्शनस्य, सांख्य दर्शनस्य पुनः उद्धाराय, पुनः अस्य स्वरूप प्रतिष्ठापनाय कपिल मुनिः तत्व समूहं, तत्वानां यः समूहः, 25 तत्वानि सांख्येयानि तानि सन्ति, तेषां सम्यक् निर्णयं कृतवान् कपिल मुनिः। कपिल मुनेः रचनाद्वयं प्राप्यते। एकं सांख्यसूत्रम्, अपरः तत्वसमास इति। रचनाद्वयं सांख्यसूत्रं, तत्वसमास इति। अग्रे वयं पठामः। एतदासीत् प्रसिद्धः सांख्याचार्यः कपिल मुनिः, आदिमः अपि प्रसिद्धः अपि। इदानीं पश्यामः यत् कपिल मुनेः साक्षात् शिष्यः आसीत्। कपिल मुनेः एव शिष्यः आसीत्, न तु शिष्यस्य शिष्य न, अपितु साक्षात् कपिल मुनेः एव शिष्यः आसीत्। कः? आसुरिः। कपिल मुनेः शिष्यः आसीत् आसुरिः।
प्राचीन ग्रंथेषु उपलभ्यते अस्य सिद्धान्तस्य विस्तृतं वर्णनम्। आसुरेः यः सिद्धान्तः आसीत् तस्य सिद्धान्तस्य विस्तृतं वर्णनं प्राचीन ग्रंथेषु उपलभ्यते। अग्रे पठामः। सांख्य दर्शनस्य प्रथमः सुसंबद्धकर्ता प्रतिष्ठापकश्च आसुरेः शिष्यः आचार्य पंचशिखः किल। अग्रे वयम् आचार्य पंचशिखस्य विषये ज्ञानं प्राप्नुमः यत् अनेन किं कृतं पंचशिख महोदयेन सांख्य दर्शनस्य सुसंबद्धता कृता। सांख्य दर्शनं सुसंबद्धीकृतम् आचार्येण पंचशिखेन। प्रथमः एतादृशः आचार्यः येन सांख्य दर्शनः सुसंबद्धीकृतः। इतोपि प्रतिष्ठा अपि वर्धिता सांख्य दर्शनस्य। केन वर्धिता? आचार्येण पंचशिखेन। कः आसीत् पंचशिखः? आसुरेः शिष्यः। तर्हि सांख्य दर्शनस्य प्रथमः एतादृशः आचार्यः येन यः सुसंबद्धकर्ता अपि आसीत्, यः प्रतिष्ठापकः अपि आसीत् सांख्य दर्शनस्य। कः आसीत् सः? सः आसीत् पंचशिखः, आसुरेः शिष्यः। कस्य शिष्यः? आसुरेः शिष्यः। एतस्य केचन सिद्धान्ताः व्यासभाष्ये उद्धृताः विषय सूत्र प्रमाणाय। एतस्य केचन सिद्धान्ताः विषय सूत्र प्रमाणाय व्यासभाष्ये उद्धृताः। मुख्यानां षष्टि विषयाणां व्याख्यापरम्। ये मुख्य षष्टि विषयाः सन्ति, ये पंचशिखस्य ये मुख्य षष्टितन्त्रं नाम ग्रन्थं रचितम्। अत्र वयं पश्यामः षष्टितन्त्रं नाम ग्रन्थं। तर्हि मुख्य विषयाः आसन् षष्टि विषयाः। तेषां षष्टि विषयाणां, तेषां मुख्यानां षष्टि विषयाणां या व्याख्या कृता, तत् व्याख्यापरं ग्रन्थं षष्टितन्त्रं नाम रचितम् आचार्येण पंचशिखेन। पंचशिखाचार्येण मुख्यानां षष्टि विषयाणां व्याख्यापरं षष्टितन्त्रं नाम ग्रन्थं रचितम्। वाचस्पतिमिश्रेण अपि ग्रन्थस्य अस्य षष्टितन्त्रस्य नामकरण सार्थकता समर्थिता। अर्थात षष्टितन्त्रं यत् ग्रन्थं तस्य नामकरणम् उचितं वा अनुचितं वा, सार्थकं वा निरर्थकं वा, तर्हि तस्य सार्थकता, नामकरणस्य सार्थकता वाचस्पति मिश्रेण अपि समर्थिता यत् नामकरणम् उचितमेव, सम्यक्। तर्हि अग्रे पठामः वयम्। अग्रिमः आचार्यः ईश्वरकृष्णः इत्यस्य आचार्यस्य लोकप्रियं प्रामाणिकं च सांख्यग्रन्थं वर्तते सांख्यकारिका इति। ईश्वरकृष्णस्य लोकप्रियं प्रामाणिकं च सांख्यग्रन्थं वर्तते सांख्यकारिका। सांख्यकारिका इति ग्रन्थोऽयं, सांख्यकारिका अयं ग्रन्थः हिरण्यसप्ततिः सुवर्णसप्ततिः वा नाम्ना ज्ञायते चीनी भाषायां। चीनी भाषायां सांख्यकारिका नाम ग्रन्थं हिरण्यसप्ततिः सुवर्णसप्ततिः वा नाम्ना ज्ञायते। शंकराचार्य सदृशेन दार्शनिकेन शंकराचार्य सन्निभेन दार्शनिकेन शारीरक भाष्यस्य सांख्यमत उपन्यस्तक्रमे ईश्वर कृष्णस्य कारिका एव अंगीकृतः सांख्य सूत्र निर्देशापेक्षया। पश्यन्तु भवन्तः यत् वयं पठामः यत् अष्टाधिक शतसंख्याकः संख्या आसीत् उपनिषदां, परं तत्रापि 10 उपनिषदानां विषये एव प्रामाणिकं वयं तत्र प्रमाणं वयं स्वीकुर्मः। यतो हि आचार्येण आद्य शंकराचार्येण तेषाम् उपरि भाष्यं कृतं वर्तते। तर्हि प्रमाणमस्ति आचार्य शंकरस्य। तो तादृशेन दार्शनिकेन शंकराचार्य सन्निभेन दार्शनिकेन शारीरक भाष्यस्य यत् सांख्यमतः आसीत् तस्य मतस्य उपन्यस्तक्रमे, तस्य मतस्य उपस्थापनक्रमे ईश्वर कृष्णस्य एव कारिका अंगीकृतः, न तु सांख्यसूत्रस्य अपेक्षया, सांख्यसूत्र निर्देश अपेक्षया आचार्येण शंकरेण शारीरक भाष्यस्य सांख्यमत उपन्यस्तक्रमे ईश्वर कृष्णस्य कारिका एव अंगीकृतः।
उपलब्धासु सांख्यकारिकायाः अग्रे वयं पठामः। उपलब्धासु सांख्यकारिकायाः विद्वत्तापूर्णासु टीकासु माठराचार्यस्य माठरवृत्तिः प्राचीनतमा। प्राचीनतमा टीका सांख्यकारिकायाः प्राचीनतमा टीका का माठरवृत्तिः। कस्य अस्ति माठरवृत्तिः? आचार्यस्य माठरस्य माठराचार्यस्य। कीदृशी टीका अस्ति? विद्वत्तापूर्णा टीका। या विद्वत्तापूर्णा टीका अस्ति तासु विद्वत्तापूर्णासु टीकासु प्राचीनतमा वर्तते आचार्य माठरस्य माठरवृत्तिः। इतोपि आचार्य गौडपादेन कृतं गौडपाद भाष्यमपि प्राचीनं प्रामाणिकं च भाष्यं वर्तते सांख्यकारिकायाः। अग्रे पठामः। कोलकाता साहित्य सीरीज इत्यस्मिन् कोलकाता साहित्य सीरीज एक श्रृंखला वर्तते। इत्यस्मिन् अद्यत्वे एव प्रकाशितः युक्तिदीपिका इत्याख्यः टीका ग्रन्थः सांख्येतिहासं ज्ञातुं महदुपादेयतां ददाति। इत्युक्ते कोलकाता साहित्य सीरीज द्वारा अद्यत्वे प्रकाशितः ग्रन्थः वर्तते युक्तिदीपिका। एषः ग्रन्थः टीका ग्रन्थः वर्तते। एषः टीका ग्रन्थः सांख्यदर्शनस्य इतिहासं प्रकटीकर्तुं यदि वयं सांख्यदर्शनस्य इतिहासं ज्ञातुम् इच्छामः तर्हि अस्य ग्रन्थस्य अत्यधिका उपयोगिता अत्यधिका उपादेयता वर्तते। इतोपि अग्रे वयं पठामः। एकः टीका ग्रन्थः तत्त्वकौमुदी आचार्यस्य वाचस्पतिमिश्रस्य तत्त्वकौमुदी। एषापि सांख्य सिद्धांत प्रकाशिका। तर्हि सांख्य सिद्धांत प्रकाशिका वाचस्पतिमिश्रस्य तत्त्वकौमुदी। लघुकायापि अग्रे पठामः। लघुकायापि गंभीरार्थ प्रतिपादिनी नारायण तीर्थस्य चंद्रिका। सांख्यकारिकाया एका अपरा टीका वर्तते चंद्रिका। कस्य? नारायण तीर्थस्य। यद्यपि लघुकाया तथापि गंभीरार्थ प्रतिपादिनी। गंभीरं यत् अर्थं तस्य प्रतिपादनं करोति चंद्रिका नाम टीका। विंध्यवासी इति आख्यस्य विंध्यवासी नाम ध्येयस्य सांख्याचार्यस्य विलक्षण सिद्धान्तानां दार्शनिक ग्रंथेषु यत्र तत्र पर्याप्तः उल्लेखस्तु प्राप्यते, परमाचार्यस्य अस्य रचना अनुपलब्धा इदानीं यावत्। एकः आचार्यः वर्तते विंध्यवासी। अस्य सांख्य दर्शनस्य अयम् आचार्यः। अस्य सिद्धान्ताः खलु विलक्षणाः। तर्हि अस्य विलक्षण सिद्धान्तानां वर्णनं दार्शनिक ग्रंथेषु यत्र कुत्रापि प्राप्यते, परम् अस्य आचार्यस्य इदानीं यावत् रचना उपलब्धा न भवति। दर्शन ग्रंथत्रयाणाम् उपरि भाष्य ग्रंथत्रयं रचितवान् सांख्याचार्यः विज्ञान भिक्षुः। आचार्यः विज्ञान भिक्षुः भाष्य ग्रंथत्रयं रचितवान् दर्शन ग्रंथत्रयाणाम् उपरि। तद् यथा सांख्यसूत्रस्य उपरि टीका कृता सांख्य प्रवचन भाष्यम्। व्यास भाष्य अस्ति। व्यास भाष्यस्य अपि उपरि टीका कृता विज्ञान भिक्षुणा योग वार्तिकम् इति नामधेयम्। और विज्ञान अमृत भाष्यस्य उपरि अपि विज्ञानामृत भाष्योपरि टीका कृता ब्रह्मसूत्रम् इति नामधेयम्। इतः अग्रे वयं पठामः। तर्हि अत्र यावत् तु अस्माभिः पठितं सम्यक् विस्तृतम्। इदानीं वयं पठामः केवलं सारगर्भितं, केवलं मुख्यबिन्दुपरकम् अध्ययनं वयं कुर्मः। अस्य व्याख्या यथा अस्माभिः दर्शन विषये पठितं, यथा अस्माभिः दर्शन विषये अत्र पठितं, तथैव अस्माभिः एतेषां विषयाणां यथा वयं पठितं प्रारम्भतः एव दर्शन विषये, सांख्य दर्शन विषये, तथैव अस्माभिः एतेषां बिन्दूनां व्याख्या स्वयमेव करणीया। अग्रिमासु कक्षासु वयम् एतेषां बिन्दूनां व्याख्यां करिष्यामः। तर्हि एकवारं बिन्दुशः वयं पठामः। अग्रिमं विषयं सांख्य तत्व मीमांसा। अति उत्तम रीत्या कृतं तत्वमीमांसा
सांख्यदर्शनेन। सांख्यदर्शनेन तत्त्वानां मीमांसा तत्त्वानां विचारः अति उत्तम रीत्या कृतः वर्तते। पंचविंशति तत्त्वानि भवन्ति सांख्यानुसारं। सांख्यदर्शनानुसारं कति तत्त्वानि भवन्ति? पंचविंशति तत्त्वानि भवन्ति। एतेषां पंचविंशति तत्त्वानां चतुर्धा कृतं वर्गीकरणम् अधोलिखितम्। एते ये पंचविंशति तत्त्वानि सन्ति एतानि यानि, तेषां पंचविंशति तत्त्वानां वर्गीकरणं चतुर्धा कृतं वर्तते। तर्हि चतुर्धा कृतं वर्गीकरणम् अत्र अस्माभिः लेखनीयम्। कथमस्ति एकवारम् अहं किञ्चित् वदन् अस्मि यत् कथमस्ति तत्र वर्गीकरणं। तर्हि वर्गीकरणविषये वयं पठामः। अस्माभिः पठितं तु अस्ति एव यत् दर्शने पंचविंशति तत्त्वानि भवन्ति। वयं पठामः यत् प्रकृतिः, पुरुषः, तर्हि एवमेव पंचविंशति तत्त्वानि। तेषु किं भवति? कानिचित् तत्त्वानि किञ्चित् तत्त्वम् एतादृक् भवति यत् सर्वेषां कारणं तु भवति, परं स्वयं कस्यापि कार्यं नास्ति, कस्यापि कार्यं न भवति। यथा प्रकृतिरस्ति। प्रकृतिः किमस्ति? सर्वेषां कारणमस्ति। सर्वेषाम् उत्पत्तिः प्रकृत्याः एव भवति, परं प्रकृतिः कस्मात् तत्त्वात् उत्पत्तिं न प्राप्नोति। कोऽपि प्रकृत्याः उत्पादकः नास्ति। तर्हि प्रकृतिः एतादृक् तत्त्वमस्ति यत् सर्वेषां कारणं तु अस्ति, परं कस्यापि कार्यं नास्ति। कानिचित् तत्त्वानि एतादृशानि भवन्ति यानि उत्पन्नानि तु भवन्ति, परं किमपि न उत्पादयन्ति। उत्पादकः न भवन्ति, स्वयं उत्पत्तिं प्राप्नुवन्ति, परं किमपि न उत्पादयन्ति। इत्युक्ते विकृतिः, मोडे बाबे केवलम् उत्पन्नाः भवन्ति, न किमपि उत्पादयन्ति। किमपि आलोचनात्मकं न वदामि अहं, नेगेटिविटीं न वदामि अहं महात्मानां विषये, केवलं विषयं स्पष्टीकुर्वन् अस्मि। पूजनीयाः सन्ति महात्मानः अपि। तर्हि केवलं विकृतिं प्रकटयितुं मया एतादृशः शब्दः प्रयुक्तः यत् कानिचित् तत्त्वानि एतादृशानि यानि न किमपि उत्पादयन्ति, स्वयमेव अपि तु स्वयमेव उत्पन्नाः भवन्ति। तानि सर्वाणि तत्त्वानि विकृतयः, विकृतिः। कानिचित् द्विविधं तत्त्वं व्याख्यातम्। इदानीं कानिचित् तत्त्वानि एतादृशानि भवन्ति यानि उत्पन्नानि अपि भवन्ति, अन्यानि तत्त्वानि उत्पादयन्ति अपि। यथा अस्मत् सदृशा वयं स्मः, वयं उत्पन्नाः स्मः, अस्माकं माता पिता अस्ति, तेभ्यः वयम् उत्पन्नाः। अस्माकं सन्तत्यः अस्ति, सन्तत्यः सन्ततिं वयम् उत्पादयामः। तर्हि वयं प्रकृतिः अपि विकृतिः अपि त्रिविधं तत्त्वं चतुर्थं तत्त्वं चतुर्विधं तत्त्वं यदि व्याख्यास्यामः तर्हि एकम् एतादृशमपि तत्त्वम् अस्ति यत् न तु प्रकृतिः अस्ति न विकृतिः अस्ति। एतस्य व्याख्यार्थं वयं पठामश्चेत् कारिका अस्ति मूल प्रकृतिरविकृतिः महदाद्यः प्रकृतिविकृतयः सप्त षोडशकस्तु विकारो न प्रकृतिर्न विकृतिः पुरुषः। अर्थात मूल प्रकृतिः अविकृतिः। महदाद् प्रकृति विकृतयः महदाद्यः सप्त प्रकृति विकृतयः। षोडशकः विकारः इत्युक्ते केवलं विकृतिः। पुरुषः न प्रकृतिः न विकृतिः। इत्थम् अस्माभिः व्याख्या करणीया भवति यत् सांख्यदर्शनस्य यानि पंचविंशति तत्त्वानि सन्ति तेषाम् अस्माभिः इत्थं प्रकारेण व्याख्या करणीया। तर्हि अग्रे सरामः चेत् सर्वप्रथमम् आयाति सत्कार्यवादः। सत्कार्यवादविषये अस्माभिः व्याख्या करणीया वर्तते, पठनीयं वर्तते यत् सत्कार्यवादः किं भवति। सांख्यस्य सिद्धान्तः अस्ति यत् उत्पत्त्याः पूर्वमेव कार्यं
कारणे अवश्यमेव उपस्थितं भवति अव्यक्त रूपेण। इत्थं कार्ये कारणे च अभिन्नता एव। यतोहि कार्यं तु कारणे अस्ति एव। तर्हि इत्थं वयं पश्यामः कार्यस्य कारणस्य च व्यावहारिकं रूपम्। सिद्धान्तोऽयं सांख्य दर्शने सत्कार्यवाद, कार्यं सत्, कार्य सत् है, कार्यं सत्यं वर्तते, अयमेव वाद रूपेण स्वीक्रियते। तस्मात् कथ्यते सत्कार्यवादः। सत्कार्यवादस्य सिद्ध्यर्थं सिद्धे हेतोः वयं पंच बिन्दवः सन्ति, तान् बिन्दून् वयम् अवश्यमेव पठामः। यथा प्रथमः असद् अकरणात् कार्यं सत्, उपादान ग्रहणात् कार्यं सत्, सर्वसंभवाभावात् कार्यं सत्, सक्तस्य सक्यकरणात् कार्यं सत्, कारणाभावात् कार्यं सत्। इत्थं वयं सत्कार्यवादं व्याख्यातुं शक्नुमः। अत्र केवलं संक्षेपेण अहं वदन् अस्मि। यदा वयं कक्षां स्वीकरिष्यामः अग्रिमां, तदा वयं व्याख्यान रूपेण सत्कार्यवादं स्वीकरिष्यामः। भवन्तः इत्थम् अस्य तत्परतां कर्तुं शक्नुवन्ति। सत्कार्यवाद विषये कारिकां स्वीकृत्य व्याख्यां कर्तुं शक्नुमः। इतोपि सत्कार्यवादे किं भवति? सत्कार्यवादस्य रूपद्वयं भवति, परिणामवादः, विवर्तवादः। परिणामवादः किं? विवर्तवादः किं? परिणामवादः भवति वस्तुतस्तु यदस्ति तत्त्वं तत्र परिणामः। यत्र परिणामः प्राप्यते परिणामवादः, यत्र परिणामः प्राप्यते तत्र परिणामवादः। यथा दुग्धं भवति, तस्य विकारः भवति, तस्य विकाररूपेण दधि प्राप्यते, तर्हि वस्तुतस्तु परिणामः प्राप्यते, दुग्धेन दधि प्राप्यते, तदस्ति परिणामवादः। विवर्तवादः यत्र आभासः आभासमात्रमेव भवति, है ना? अस्माभिः खादितं यत् बुड्डिके बाळ, बुड्डिके बाळ खादितं न वा? तर्हि किम् अस्ति? यद्यपि आभासः तु नास्ति, किञ्चित् तु खादितमेव, परं जिह्वायां यदा ते तत्पदार्थं गच्छति तदैव समाप्तं भवति। आभासः। विवर्तवादः इत्युक्ते आभासः, केवलं दृश्यते, वास्तविकस्थितौ न भवति। यथा अंधकारे रज्जुः अस्ति, रज्जौ भ्रान्तिः भवति सर्पस्य, वस्तुतस्तु सर्पः नास्ति, तथापि आभासः, सर्पस्य आभासः, तदेव विवर्तवादः। सत्कार्यवादस्य रूपद्वयं, परिणामवादः, विवर्तवादः। इतोपि अत्र वयं संक्षेपेण पठन्तः स्मः। विस्ताररूपेण पठामश्चेत् इतोपि व्याख्या विस्तृता भवितुं शक्नोति। अग्रे सांख्यस्य वास्तववादः। एवमेव अस्माभिः सांख्यस्य वास्तववादविषये अपि पठनीयं। विस्ताररूपेण कक्षा विस्तृता न स्यात्, विस्तार भयेन वयं संक्षिप्त रूपेण पठामः। जनन मरण करणानां प्रतिनियमात् अयुगपद प्रवृत्तिश्च पुरुष बहुत्वं सिद्धं त्रैगुण्य विपर्ययाच्चैव। सांख्यस्य वास्तववाद रूपेण यदा वयं पठामः, सांख्य दर्शनं द्वैतमतं प्रतिपादयति। एकं पुरुष तत्त्वं स्वीकरोति, एकं प्रकृति तत्त्वं स्वीकरोति। तर्हि अस्य व्यावहारिकतापि वर्तते यत् पुरुषः प्रकृतिः उभयविधं तत्त्वं पृथक् वर्तते। पुरुषः पृथक्, प्रकृतिः पृथक्। एवं विस्तार रूपेण यदि वयं पठामश्चेत् विस्तृता कक्षा स्यात्। कारिकाम् आश्रित्य अस्माभिः सांख्यस्य वास्तववादः पठनीयः। एवमेव प्रकृतेः सिद्धिः। प्रकृतेः सिद्धिः इत्युक्ते प्रकृति अस्ति वा नास्ति वा, अस्ति चेत् कथम् अस्ति, तस्य सिद्धिः करणीया भवति। तर्हि कारिकायाः आश्रयः एव अस्माभिः स्वीकरणीयः। भेदानां परिमाणात्। प्रकृतिः अस्ति, भेदानां परिमाणात्, भेदानां समन्वयात्। शक्तितः प्रवृत्तेश्च प्रकृतिरस्ति, कारण कार्य विभागात् प्रकृतिः अस्ति।
वैश्वरूपस्य अविभागात् प्रकृतिः अस्ति। इत्थम् अग्रे पठामः। प्रकृतेः स्वरूपम्। प्रकृतेः किं स्वरूपम् अस्ति? प्रकृतिः त्रिगुणात्मिका वर्तते। सत्त्वरजस्तमस् गुणत्रयम् प्रकृतौ वर्तते। यतो हि प्रकृतिः शाश्वत रूपेण भवति, प्रकृतिः स्वतंत्र रूपेण भवति। अतः प्रकृत्याः वैशिष्ट्यं यत् प्रकृतिः अव्यक्तं वर्तते, प्रधानं वर्तते, न जन्म इत्युक्ते अजा वर्तते, अनुमानयुक्ता वर्तते, प्रसव धर्मिणी वर्तते। यतो हि प्रसवः भवति प्रकृत्याः, प्रकृते महान् सतो अहंकारः, प्रसव धर्मिणी वर्तते प्रकृति। इतोपि अवस्था द्वयं भवति प्रकृत्याः, साम्यावस्था वैषम्यावस्था च। संक्षिप्त रूपेण एतावदेव प्रकृतेः स्वरूप विषये। अग्रे प्रकृतेः गुणत्रयम्। गुणत्रयं भवति प्रकृतौ सत्त्वरजस्तमस्। एतेऽपि त्रयः गुणाः अपि प्रीत्य प्रीति विषादात्मकाः, प्रकाश प्रवृत्ति नियमार्थाः, प्रीत्यात्मकाः, अप्रीत्यात्मकाः, विषादात्मकाः। प्रकाशात्मकाः, प्रकाश प्रवृत्त्यात्मकाः, नियमात्मकाः। अन्य अन्य अभिभव, अन्य अन्य आश्रय, अन्य अन्य जनन, अन्य अन्य मिथुन। अन्य अन्य अभिभव वृत्तयः, अन्य अन्य आश्रय वृत्तयः, अन्य अन्य जनन वृत्तयः, अन्य अन्य मिथुन वृत्तयश्च गुणाः भवन्ति। गुणानां यत् स्वरूपं पश्यामश्चेत् सत्वं यत् भवति तत् लघु प्रकाशकम् इष्टं। सत्वगुण सत्वं भवति लघु प्रकाशकम् इष्टं। रजस् यत् भवति उपष्टम्बकं चलम्, उपष्टम्बकं चलं च रजः। तमस् यत् भवति गुरुवर्णकमेव तमः। संक्षिप्त रूपेण एतावदेव गुणानां स्वरूप विषये। इदानीं पठामः पुरुषः। यः यः एकं तत्त्वम् अस्ति, न प्रकृतिः न विकृतिः। सांख्यस्य यः यः पुरुषः अपि कथ्यते, सांख्यस्य आत्मा एव अस्ति। वयं पश्यामः व्यावहारिके जीवने यत् अहम् अस्मि, इयं मम लेखनी अस्ति, इदं मम गृहम् अस्ति, इयं मम पुस्तिका अस्ति, एषा मम भगिनी अस्ति, एषा मम पत्नी अस्ति। यत्र मम अहं किम् आत्मनः एव परिचयः भवति। यदा ज्ञाता भवति, चैतन्यं यत् भवति तत् खलु आत्मा एव। तर्हि ज्ञः विषये, पुरुष विषये एतावदेव संक्षिप्त रूपेण संक्षिप्त रूपं स्वीकृत्य वयम् अग्रे पठामः। पुरुषस्य सिद्धिः। सांख्य दर्शने पुरुषस्य अस्तित्व विषये सिद्धिः प्रस्तुतीकृता। पुरुषः अस्ति इति सिद्धं कृतं वर्तते। पुरुषः अस्ति कथं? संघात परार्थत्वात् पुरुषः अस्ति। यह संघः, यह समूहः तस्य परार्थत्वात्। यत्किमपि जगति वस्तु अस्ति तत् अपरस्य कृते वर्तते, न तु स्वस्य कृते। तस्मात् पुरुष अनेन सिद्धं भवति पुरुषः अस्ति। तर्हि संघात परार्थत्वात् पुरुषः अस्ति, त्रिगुणादि विपर्ययात् पुरुषः अस्ति, अधिष्ठानात् पुरुषः अस्ति, भोक्तृभावात् पुरुषः अस्ति, कैवल्यार्थं प्रवृत्तेः च पुरुषः अस्ति। तर्हि पुरुषस्य सिद्धिः इत्थं वयं संक्षेपेण कुर्मः। अग्रे सरामः चेत् जगतः विकासः। जगतः विकासः कथं भवति? प्रकृतेः पुरुषस्य च संयोगेन एव सृष्टिः उत्पद्यते। उभयोः संयोगः एव सृष्टेः उत्पादकः। पुरुषस्य दर्शनार्थं, कैवल्यार्थं तथा प्रधानस्य पंगवन्धवत् उभयोरपि संयोगस्तत्कृतः सर्गः। इत्युक्ते द्वयोः यत् संयोगः, तेन स संयोगः एव सृष्टेः कारणभूतः। पुरुषस्य दर्शनार्थं, प्रधानस्य च कैवल्यार्थं द्वयोः यः संयोगः
स एव सृष्टेः कारणभूतः, स एव जगतः कारणभूतः। अग्रे सरामश्चेत् गुणक्षोभः। प्रलयदशायां प्रकृत्याः साम्यावस्था दृश्यते। इत्युक्ते सत्त्वरजस्तमस् गुणत्रयं साम्यावस्थायां भवन्ति। तदा यदि पुरुषेण सह प्रकृत्याः संयोगः भवति यदा, तदा गुणेषु क्षोभः भवति। यदा गुणक्षोभः भवति, गुणेषु क्षोभः उत्पन्नः भवति, तदैव सृष्टेः आरम्भः भवति। सः अस्ति सृष्टेः आरम्भः। तथा वयम् अग्रे सरामः। महत् तत्त्वम्। महत् तत्त्वं प्रकृतेर्महः ततोऽहङ्कारः तस्मात् गणश्च षोडशकः। तर्हि महत् तत्त्वं, महत् तत्त्वं जगतः उत्पत्तौ बीजरूपमेव भवति। आभ्यन्तरिक दृष्टौ बुद्धि कथ्यते महत्। बुद्धि विषये महत् कथ्यते। बुद्धि किं भवति? एकवारं किञ्चित् जलं पिबामि। निश्चयात्मिका बुद्धि अध्यवसायः बुद्धेः धर्मः। इत्युक्ते महत् तत्त्वं प्रकृतेर्महत् ततोऽहङ्कारः। अहङ्कारः महत् तत्त्वानन्तरं द्वितीयं तत्त्वम् अहङ्कारः। अहमस्मि, मम अस्ति, एतादृशं स्वाभिमानम् अभिमानं वा अहङ्कारः भवति। अहङ्कारस्य एव कारणमस्ति। अहङ्कारं किं भवति? अहङ्कारं त्रिविधं भवति, सात्विकं, तैजसं, तामसं च। तर्हि विस्ताररूपेण विस्तृतकक्षायां वयं पठिष्यामः। अग्रे वयं पठामः मनः, उभयात्मकं मनः। एकादश इन्द्रिय, एकादशभूतम् इन्द्रियं मनः। यतो हि ज्ञानेन्द्रियेषु अपि परिगणितं भवति, कर्मेन्द्रियेषु अपि कर्मेन्द्रियेषु अपि परिगणितं, ज्ञानेन्द्रियेषु अपि। तस्मात् उभयात्मकं मनः, संकल्प विकल्पात्मकं मनः। एवं वयं पठामः मन विषये। अग्रे सांख्य ज्ञान मीमांसा। सांख्यस्य ज्ञान विषये यदा वयं पठामः, तर्हि अति विस्तृतं विषयं वयं स्वीकुर्मः, अति विस्तृतं विषयं पश्यामः। तत्र किं भवति? प्रमाता, प्रमेय, प्रमाणञ्च। प्रमाता इत्युक्ते यः ज्ञातुम् इच्छति, यः ज्ञातुं प्रयतते, स खलु प्रमाता। प्रमेयं किं? ज्ञातं वस्तु एव प्रमेय कथ्यते। प्रमाणं किं? येन साधनेन ज्ञानोत्पत्तिः भवति, येन साधनेन वयं जानीमः यत् ज्ञातव्यं वस्तु, येन साधनेन वयं जानीमः, तत् खलु प्रमाणं वर्तते। तर्हि अग्रे प्रमाणानि सांख्ये प्रमाणत्रयं स्वीक्रियते। दृष्टम्, अनुमानम्, आप्तवचनं च। सर्वप्रमाणसिद्धत्वात् त्रिविधं प्रमाणमिष्टं प्रमेयसिद्धि प्रमाणाद्धि। तर्हि दृष्टम् इत्युक्ते प्रत्यक्षं, यत् साक्षात् अस्माकम् इन्द्रियगोचरं यत् किमपि भवति, तत् खलु प्रत्यक्षम्। अनुमानं द्विविधं मन्यते सांख्ये, वीतम् अवीतं च। तर्हि अनुमानमेव। अग्रे शब्द प्रमाणं यदा वयं पश्यामः, तर्हि आप्तवचनं शब्दः। अग्रे सांख्य कर्तव्यशास्त्रं किं भवति? अस्माकं प्रथमा एव कारिका अस्ति, दुःखत्रयाभिघाता जिज्ञासा तदपघातके हेतौ दृष्टे सा पार्था चेत् एकान्ततः अत्यन्ततः अभावात्। तर्हि कर्तव्यमस्ति दुःखत्रयं, त्रयाणां दुःखानां निवृत्तिः कथं स्यात्? आध्यात्मिकं दुःखमस्ति, आधिभौतिकमस्ति, आधिदैविकमस्ति। आध्यात्मिके दुःखे अपि शारीरिकं मानसिकं च दुःखमस्ति। शारीरिके किं भवति? यदस्माकं ज्वर इत्यादिकं किमपि भवति, त्रिदोषजन्यं यत् भवति। इतोपि
यत्किंचित् पिपासा अस्ति, बुभुक्षा अस्ति, प्राकृतिक रूपेण यत्किमपि बुभुक्षा अस्ति परं भोजनं न मिलति तदपि दुःखमेव। पिपासा अस्ति, जलं न मिलति, दुःखमेव। स्वाभाविकं नैसर्गिकं दुःखमस्ति। इतोपि मानसिकं दुःखं काम, क्रोध, लोभ, मोह, मद, मात्सर्य इत्यादि इत्यादयः ये उत्पादकः तादृशं दुःखम् आध्यात्मिकं दुःखं मन्यते। इतोपि आधिभौतिकं दुःखं मानवैः, पशुभिः, सर्पैः, मृगैः इत्यादिभिः यत् दुःखोत्पत्तिः यत् दुःखं भवति तत् खलु आदिभौतिकं दुःखं भवति। भौतिक पदार्थैः यत् दुःखं भवति तत् खलु आदिभौतिकं भवति। आधिदैविकं यत् अलौकिकैः दैविकैः यत् दुःखं भवति तत् खलु आदिदैविकं भवति। यक्षादिभिः, राक्षसादिभिः, भूतादिभिः यत् दुःखं भवति, किंचित् अतिवृष्टिः, अनावृष्टिः, तीव्रवातः इत्यादिभिः यत् दुःखं भवति तत् खलु आदिभौतिकं दुःखं भवति। इत्थं सांख्यकर्तव्यशास्त्रविषये किञ्चित् विचारः प्रस्तुतः। इदानीं वयं पठामः विवेकज्ञानं। सांख्य दर्शने किं भवति? प्रकृतिः पुरुषस्येति। इतोपि 25 तत्त्वानि सन्ति। वयं यदि पठामः तर्हि वयं ज्ञास्यामः यत् ज्ञः पुरुषः आत्मा अस्य ज्ञानेन यदा वयम् अस्य ज्ञानं प्राप्नुमः, यदा एतादृशं ज्ञानं वयं प्राप्नुमः तदा अस्माकं कृते विवेकज्ञानं भवति। और विवेकज्ञानानन्तरमेव अपवर्गः। अपवर्गः इत्युक्ते किं? फलप्राप्तिः। अपवर्गः फलप्राप्तिः। फलं किम्? अस्माकं पठितं धर्म अर्थ काम मोक्ष पुरुषार्थ चतुष्टयम्। मोक्ष प्राप्त्यर्थमेव वयं कर्मत्रयं कुर्मः। धर्मं कुर्मः, कामं कुर्मः, अर्थं प्रति कर्म कुर्मः। तर्हि कर्मत्रयमेव मोक्षार्थं वयं कुर्वन्तः स्मः। तर्हि प्रकृत्याः पुरुषस्य च परस्परं यः वियोगः वस्तुतस्तु किमस्ति? यत् पुरुषः तु न लिपायमानः भवति, न लिप्तः भवति, परं प्रकृतिः एव पुरुषं स्वीकरोति, प्रकृतिः एव पुरुषं त्यजति। तर्हि यदा प्रकृतिः पुरुषं त्यजति स खलु अपवर्गः, दुःख निवृत्तिः, वास्तविक नितांत ऐकांतिक दुःख निवृत्तिः, तदेव अपवर्गः। अग्रे वयं पश्यामः जीवन मुक्तिः, विदेह मुक्तिः। किं भवति? यदा वयं जीवामः, जीवनं व्यतीतं वयं कुर्वन्तः स्मः, तदा अस्माकं मस्तिष्के, अस्माकं बुद्धौ ज्ञानं भवति यत् जगत् इदं दुःखालयं, जगदिदं निरर्थकम्। इतोपि यत् परमात्म तत्त्वं, यत् आत्मतत्त्वं, यत् तत्त्वं न जायते न म्रियते, एतादृक् अस्माकं विवेकज्ञानं भवति। तद् अस्मिन् जीवने जीवति सति एव अस्माकं जीवन मुक्तिः। एतादृशी मुक्तिः खलु जीवन मुक्तिः। परं यदा वयं पूर्णरूपेण संपूर्ण आयुं स्वीकृत्य अस्मात् जगतः यदा गच्छामः, शरीरम् अत्र एव वयं, आत्मा यदा शरीरम् अत्रैव त्यजति तदा या मुक्तिः सा खलु विदेह मुक्तिः भवति। इदानीं समीक्षा विषये, समीक्षायां यदा वयं पठामः तर्हि अस्माभिः दर्शनशास्त्रस्य संपूर्णा एव चर्चा। यत् दर्शनशास्त्रे किम् आचार्यैः किम् उचितं, किं सारगर्भितं, किम् कृतं, किम् एतादृशमपि कृतं यत् नास्ति साक्षात् औचित्यपूर्णं, तत्सर्वम् अस्माभिः वर्णनीयम्। अतः इत्थम् अस्माभिः संपूर्णस्य पाठ्यक्रमस्य तत्परता करणीया। इत्थमेव अस्माभिः पौनःपुन्येन संस्कृतं श्रवणीयं, पौनःपुन्येन पाठ्यक्रमस्य संस्कृतमाध्यमेन अध्ययनं करणीयं, पौनःपुन्येन अस्माभिः आचार्य कपिलदेव द्विवेदीकृत रचनानुवाद कौमुद्याः अभ्यासः अनुवाद तदनुगुणं संस्कृत अनुवादाभ्यासः करणीयः। इत्थं वयं निश्चयेन सफलताम् आप्स्यामः।
अस्तु, नमो नमः। पुनः मिलामः अग्रिमायां कक्षायां। तावत् सर्वेभ्यो मे नमः।